श्रेम रेम ग्लाँ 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 वरा वरा रेम क्लेम क्लौंग गम गणपतये नमः वर वरद सर्वजनं मे वशमो नय स्वाहा ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः देवशक्ति का नमः ॐ नमः शिवाय ॐ ॐ ॐ श्री वरभ्यो नमः मघले चल वेणु दत्तात्रेय स्वामिने नमः ॐ ऐं ॐ शां हं जं ऐं ॐम त्रं ग्लं ॐ नम शिवाय वेणुदत्तात्रेय नमः ॐन्द्रौ ग्रूं श्रीं वेणुदत्तलक्ष्मीदेव्यै नमः ॐ ह्रीं ह्रौं ह्रीं रौं विष्णुशक्तये नमः ॐ नमः ॐ श्रीमात्रे नमः ॐ नमः शिवाय नमः शिवाय नमः शिवाय नमः शय नमः शिवाय नमःय शय शय नमः शिवाय ॐ नमः शिवाय प्रदोषस्तोत्राष्टकम् सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवी ब्रवीम्युपम्युपनिषद्हृदयं ब्रवीमि संसारं संसारमुल्भणमसारमवाप्तजन्तोः सारोयमीश्वरपदाम्बुरुहस्य सेवा सत्यं ब्रवीमि सरलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषदृदयं ब्रवीमि संसारमुल्बणमसारमवाप्यजन्तोः सारोऽयमि शरपदाम्बुरुहस्य सेवा येनाश्चयन्ति गिरिशं समये प्रदोषे ये नाटिटम शिवम बिप्रनमन्ति ज्ञान्ये ये तत्कधां त्रुटिपुतै नपि बन्नपि वन्तु मूढा मूडाते जन्म जन्मसु भवन्ति नरादरिद्राः ये वै प्रदोष समये परमेश्वरस्य

नृत्यं विधातुमभिवन्त्यतिशूलपाणौ देवः प्रदोषसमयेनुभजन्ति सर्वे वाग्देवी कृतवल्लकीशतमुखो वेणुं ददत् पद्मजस्थालो निद्रकरो रमा भगवती ज्ञेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपटुर्देवा समन्तास्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिं गन्धर्वयक्षपथगोरगसिद्धसाध्या विद्याधरामरपराप्सरसामृणांश्च

सर्वे प्रसिद्धंति सुराधिनादा येषते तनय पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिग्रहैव योनिं ये नयज्ञाद्यैषु कर्मभिः atof दारिद्र्यमापन्नः पुत्रष्टे तेजभामिनी तद्

लोका लोकासमस्तादृणो भवन्तु ॐ शान्ति शान्ति शान्तिः स्वस्ति ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय